జగద్భవతిరేవస్మరారి త్వయ్యేవ తిష్ఠతి జగన్మృఢ విశ్వనాథ త్వయ్యేవ గచ్ఛతి లయం చారుచంద్రావతంసం రత్నాకరకూజలాంగం
सुमृगवरा वीतिहस्तं प्रसन्नम् पद्मासीनं समन्ता स्तुतिममरगणे व्याघ्रगतिं वशानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं मुक्तापीतपयोदमौक्तिकजवा वर्णैर्मुखैर्पञ्चभिश्च्यक्षैरञ्जितमीशविन्दुमुकुटं पूर्णेन्दुभोगिप्रभं चूलं टङ्ककृपाणवज्रदहनान् नागेन्द्रकङ्कुशान् हर्षं भीतिहरं दधा नमिता कल्पोज्ज्वलं चिन्तये आद्यन्तमङ्गलमजातसमानभाव मार्यं समीसमजरा मरमात्मदेव पञ्चाननं प्रबलपञ्चविनोदशीलम् सम्भावये मनसि शङ्करमम्बिकेशम् शूराहीटङ्कघण्टा शिश्रणिपुलित्सपासाग्निदधानम् ज्योतिषीतान्सुखण्डप्रतिघटितजटा पारमोचिन्तनेत्रम् तारकल्पाभिमाभिरामापघनमितार्थप्रदं सुप्रसन्नं पदमस्तं पञ्चवक्त्रं स्फटिकमणिनिभं पार्वतीशम् दृष्टारूपिव्रजानां प्रबलभवभयादियं नमस्यन्ति देवा यश्चित्ते सम्प्रविष्टोऽव्यवहितन्मनसा ज्ञानमुक्तानां च लोकानामाधिदेवः स जयतु भगवा श्रीमहाकालनामा ोमरेका महिबलययुतं यक्षदुर्गपारम् बालार्कायुततेजसं भ्रतजटा चूटेन्दुखण्डोज्ज्वलं नागेन्द्रैकृतभूषणं जपवटीं शूलं कपालं करी खटवाङ्गं सततं त्रिनेत्रविलसत् पञ्चाननं सुन्दरं व्याघ्रतत्परिधानमाब्जनिलयं श्रीनीलकण्ठं भजे मध्याह्नार्कसमप्रभं सशिधरं भीमाष्टहासोज्ज्वलम्